ओम सर्वेभ्यः नमस्कारः। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। रौद्रारहन्ति चणैर्गुण्यैर्महर्षिभिर्हरतिमम् तोष्टुयमानोऽप्यमुनो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तस्य एकवारं स्मरणं करिष्यते। ततः अपि पूर्वं अ, अस्यां कक्षायां विनूतनतया प्रविष्टाः सन्ति ये विद्यार्थिनः। तैः सह पठितस्य भागस्य काचित् चर्चा क्रियते। अहं भावयामि यत् भवन्तः इतः पूर्वं प्रवृत्तानां पाठानां विषये किञ्चित् श्रुतवन्तः स्युः। तत्र सर्वेऽपि पाठाः इतः पूर्वं यदि नापि श्रुताः तर्हि केचन वा पाठाः भवद्भिः श्रुताः स्युः। अ, वैयाकरणसिद्धान्तकौमुद्यां कृदन्तप्रकरणं नाम तत्र अष्टाध्याय्यां तृतीयाध्यायस्य प्रथमपादस्य धातोः इति सूत्रादारभ्य तृतीयाध्यायस्य समाप्तिं यावत् तिङ्भिन्नाः ये प्रत्ययाः उक्ताः तेषां सर्वेषामपि ग्रहणं कृतम् अस्ति। तत्रापि तव्यत्तव्यानीयरः इत्यतः उणुल्त्रिचौ इत्यतः च पूर्वं तृतीयाध्यायस्य प्रथमे पादे ये कृतप्रत्ययाः भवन्ति ते कृतप्रत्ययाः कृत्यप्रत्ययाः इति नाम्ना ज्ञायन्ते। तत्र कृत्याः इति कश्चन अधिकारः अपि कृतः अस्ति। ततः तदुत्तरम् अवशिष्टाः ये प्रत्ययाः ते कृत्प्रत्ययाः नाम द्विधा भेदः कृत्यप्रत्ययाः कृतप्रत्ययाः च। तत्रापि तृतीयाध्यायस्य प्रथमे पादे द्वितीये पादे ये कृतप्रत्ययाः सन्ति तेषां कृते कौमुद्यां पूर्वकृदन्तप्रकरणम् इति नाम कृतं दृश्यते। ततः सूत्रकारः उणादयो बहुलम् इति पठति। अतः भट्टोजिदीक्षितमहोदयेन अत्र उणादिसूत्राणां पाठः कृतः। नाम पूर्वकृदन्तप्रकरणं समाप्य ततः उणादिसूत्राणि पठितानि। तदनन्तरं तृतीयाध्यायस्य नाम अष्टाध्याय्याः तृतीयाध्याये तृतीयाध्यायस्य द्वितीये पादे
क्षन्तव्य तृतीये पादे चतुर्थे च पादे ये प्रत्ययाः पठिताः सन्ति तेषां प्रत्ययानां कृते उत्तरकृदन्तप्रकरणम् इति नाम दत्तम्। अतः मनसि स्थापयेम कृत्यप्रकरणं नाम समग्रमपि कृत्प्रकरणं चतुर्धा विभक्तम् अस्ति। कृत्यप्रकरणं, पूर्वकृदन्तप्रकरणं, तृतीयम् उणादिप्रकरणं, चतुर्थम् उत्तरकृदन्तप्रकरणम्। उणादिसूत्राणि अपि येषां प्रत्ययानां विधानं कुर्वन्ति ते प्रत्ययाः कृतप्रत्ययाः एव उच्यन्ते। अतः कृत्सु एव उणादीनामपि पाठः भट्टोजीदीक्षितमहोदयेन अत्र ग्रन्थे कृतः अस्ति। किञ्च स्वयं सूत्रकारेण उणादयो बहुलमिति उक्त्वा कृत्सु एव एतेषां ग्रहणं कृतम् अस्ति। अस्तु, अन्यं विशेषं तु भवन्तः क्रमशः ज्ञास्यन्ति अथवा ज्ञातवन्तः स्युः एव यदि एतावता प्रवृत्ताः पाठाः भवद्भिः श्रुताः स्युः। ते च सर्वेपि पाठाः अस्माभिः टेलिग्राम् मध्ये स्थापिताः एव सन्ति, अग्रे चापि स्थापयिष्यन्ते, भवद्भिः श्रुताः स्युः। इदानीं वयं प्रकृतम् अनुसरामः। अस्माकं क्रमे पूर्वकृदन्तप्रकरणं प्रचलति। तत्रापि गतपाठः यः प्रवृत्तः सः पूर्वकृदन्तप्रकरणस्य पञ्चविंशः पाठः प्रवृत्तः। तस्मिन् पञ्चविंशे पाठे अस्माभिः यद्यत् पठितं तस्य एकवारं वयं स्मरणं कुर्मः। अहं फलके पुस्तकं दर्शयामि। आम्, अन्ये भवद्भिः एतत् पुस्तकम् अत्र दृश्यमानं स्यात्। तत्र वस्तुतः गते पाठे अस्माभिः वार्तिकं पठितं कप्रकरणे मूलविभुजादिभ्य उपसङ्ख्यानम् इति। क प्रत्ययस्य प्रसङ्गः अत्र प्रचलति स्म इतः अपि प्राक्तने पाठे। तत्र सूत्रं पठितमासीत् तुन्दशोकयोः परिमृजापनुदोः इति। तुन्दशोकयोः कर्मणोः उपपदयोः आभ्यां कः स्यात् नाम कप्रत्ययः स्यात्। तत्रापि एकं वार्तिकं पठितमासीत् आलस्य सुखाहरणयोरिति वक्तव्यम्। तत्र च उदाहरणानि क्रमशः तुन्दं परिमार्ष्टीति तुन्द परिमृजः अलसः शोकापनुदः सुखस्य आहर्ता इति शोकापनुदः इति रूपं साधितम्। अलसातन्यत्र तुन्दपरिमार्जः एव यश्च संसारासारत्वोपदेशेन शोकम् अपनुदति सः शोकापनोदः इति विगतपाठे विस्तरेण अस्माभिः पठितम्। एतत् किमर्थं किञ्चिदेव अत्र उक्तं यतः कप्रकरणम् अत्र वर्तते, कप्रत्ययस्य प्रसङ्गः अत्र अस्ति। अतः गते पाठे पठितं विषयं भवन्तः सुष्ठुतया स्मर्तुं यथा शक्नुयुः तथा। तत्र मूलविभुजादिगणः कश्चन कृतः। तत्र केचन शब्दाः पठिताः। एकनिमिषं, कोऽपि प्रविशति। अस्तु। तर्हि ते शब्दाः कप्रत्ययान्ताः पठिताः। अतः कप्रकरणे अस्मिन् नाम क इत्याख्यस्य प्रत्ययस्य अस्मिन् प्रकरणे मूलविभुजादयः शब्दाः केचन कप्रत्ययान्ताः पठनीयाः। यथा मूलानि विभुजति इति मूलविभुजोरथः इति उदाहरणं तत्र साधितम्। एषः आकृतिगणः भवति यतः महीं धरति इति अर्थे महि इति उपपदे सति धृं धारणे इति धातोः अपि कप्रत्यये सति महीध्रः इति रूपं सिद्ध्यति। एवं कुं धरति इति उध्रः
कुशब्दस्य अर्थः अपि सः एव यः अर्थः मही इति इत्येतस्य शब्दस्य भवति। अतः कु अर्थात् पृथ्वी, कुं धरति इति कुध्रः, गीलति इति गीलः यः तत्र निगरणक्रियां करोति सः गीलः भवति। एतदपि अस्माभिः पठितं। तदनन्तरम् अस्माभिः सूत्रं पठितमासीत् प्रेदाज्ञः इति। दारूपा जानातेश्च नाम दा धातुः यः अस्ति तस्मात् ज्ञान अवबोधने इति च यः धातुः अस्ति तस्माच्च प्रोपसृष्टात् नाम प्र उपसर्गः यदा भवति तदा कर्मण्युपपदे उपपदं च तत्र यदा कर्मभूतं भवति तदा कः स्यात् नाम क इति प्रत्ययो भवति। एषः अणः अपवादः भवति इति च तत्र पठितम्। अतः सर्वं प्रददाति इति सर्वप्रदः सर्व उपपदे सति प्र उपसर्गपूर्वकात् दा धातोः कप्रत्यये इदम् उदाहरणम् अस्माभिः साधितम्। पथि प्रज्ञः पन्थानं प्रजानाति इति पथि प्रज्ञः इति इदं च अस्माभिः उदाहरणं साधितम्। ततश्च अत्र कश्चन सिद्धान्तः पठितः अनुपसर्गः इत्युक्तेः न तत्र अनुपसर्ग अनुपसर्गस्य इत्येतस्य अत्र अनुवर्तनं भवत्येव इति। अतः प्रकृते आम्, प्रात् अन्यस्मिन् सुपि नकः इति क्षणं केचन प्रविशन्ति कक्षाम्। किमुक्तं प्रात् अन्यस्मिन् सुपि नकः नाम प्र इति अस्मात् उपसर्गात् भिन्नः यदि भिन्नं यदि सुबन्तं भवति तदा कप्रत्ययः न भवति। तद्यथा गोसम्प्रदायः इति। अतः प्रकृते तु अणप्रत्ययः एव भवति इति अस्माभिः सर्वमपि विस्तरेण तत्र पठितम्। ततः सूत्रम् अस्माभिः पठितं समीख्यः। अस्य अर्थः दृष्टः आसीत् यत् सुबन्ते कर्मण्युपपदे सति सम् इति उपसर्गपूर्वकात् चक्षिङ् इति धातोः स्थाने भवति आख्या इति आदेशः तस्मात् क इति प्रत्ययः भवति इति अस्माभिः पठितम्। अतः गाः सञ्चष्टे इति अस्मिन् अर्थे गोसङ्ख्यः इति उदाहरणम् अस्माभिः विस्तरेण साधितमासीत्। अनन्तरं अन्यः गापोष्टक् इति सूत्रस्य अस्माभिः आरम्भः कृतः। अस्य अर्थः उदाहरणं च अस्माभिः साधितमासीत्। अनुपसृष्टाभ्याम् आभ्यां नाम गाधातुः पाधातुः च यः वर्तते आभ्यां सह यदा उपसर्गस्य प्रयोगः न कृतः वर्तते उपसर्गपूर्वकत्वं यदा न भवति अपि च अनुपसृष्टाभ्याम् इति तु अर्थः अत्र आतोनुपसर्गे कः इत्यतः अनुपसर्गे इत्येतस्य अनुवृत्त्या लभ्यते इत्यपि अस्माभिः गते पाठे विस्तरेण चर्चितम्। टक् स्यात् टक् इति प्रत्ययः भवति कर्मण्युपपदे कर्मणि उपपदे सति इति। ततः अस्माभिः रूपं साधितं सामगः सामगी इति रूपद्वयं तत्र अस्माभिः साधितमासीत्। तत्र साम गायति इति अर्थे सति सामन् इति उपपदे सति गै शब्दे इति धातोः कर्मण्यण इति यः अण् प्राप्तः भवति तस्य अणः बाधं कृत्वा अत्र टकः विधानं क्रियते टक् प्रत्ययः विधीयते। गै एतस्य ऐकारस्य आत्वादिकं कृत्वा तत्र अ, टकः तत्र अकारः अवशिष्यते
आदौ लोप इति च इत्यनेन आकारस्य लोपे सति सामग् असामग इति रूपं पुल्लिङ्गे साधितं। टक् टित् अस्ति इति कारणतः स्त्रीत्वविवक्षायां तत्र टिड्ढाणयद्वयसजदघ्नैमात्र च तय ठक्टङ्कैङ् इत्यनेन सूत्रेण पक्षे नाम स्त्रीत्वपक्षे ङी प्रत्ययः भवति सामगी इति रूपं सिद्धं भवति इति अस्माभिः एतावान् विषयः विस्तरेण गते पाठे पठितः आसीत्। एषः पञ्चमेशः पाठः अस्माकं क्रमे प्रवृत्तः। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य षड्विंशः पाठः आरब्धः भवति। आ, इतः अग्रे अस्माभिः पठनीयमस्ति नाम गापोष्टक इति सूत्रे एव अग्रिमः विषयः अस्माभिः अधुना पठनीयः अस्ति। उपसर्गे तु सामसङ्गायः इति उच्यते अग्रे। कोऽर्थः नाम तत्र आतोऽनुपसर्गे कः इत्यस्मात् अनुपसर्गे इत्यस्य अनुवर्तनम् अस्ति गापोष्टक इति सूत्रे इत्युक्तं खलु। नाम गाधातुः पाधातुः वा अनुपसर्गः एव अपेक्षितः। नाम आभ्यां धातुभ्यां पूर्वम् उपसर्गः नापेक्षितः। अतः यदा तु आभ्यां धातुभ्यां पूर्वं कश्चन उपसर्गः भविष्यति तदा तु टक् न भविष्यति अपि तु अण एव भविष्यति कर्मण्यण इत्यनेन। अतः साम संगायति इति सामसंगायः नाम सामवेदम् अथवा सामवेद मन्त्रांशं सामवेदांशम् अथवा सामवेदमन्त्रान् सम्यक्तया गायति यः सः सामसंगाय। सामगः तु सामान्यतया यः सामगायति सः सामगः अथवा या सामगायति सा सामगी। यदा तु उपसर्गः योजितः सम् इति तदा तु टक् न भविष्यति अण एव भविष्यति। तर्हि साम संगायति इति विग्रहे सामन् इति न, सामन् इति कर्मण्युपपदे सामन् इति तस्य मूलशब्दः यः भवति सुपहलुकः अनन्तरं सामन् सं गै अण ततः धातोः आत्वं भवति। तत्र आदेच उपदेशेषिति इत्यनेन सामन् सं ग आ गा अण् आतो युक्चण् कृतोः इत्यनेन युगागमः भवति। सामन् सं गाय अ ततः नलोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण सामन् इत्यत्र विद्यमानस्य नकारस्य लोपः भवति। साम सं गाय अ मौनुस्वारः इत्यनेन मकारस्य सम् इत्येतस्य मकारस्य अनुस्वारः भवति साम संगाय। विभक्तिः अत्र आयाति सुप्रत्ययः तस्य ऋत्वविसर्गादिकं कृत्वा सामसंगायः इति रूपं सिद्धं भवति। अतः किमपि नास्ति एतत् वस्तुतः दलकृत्यमेव अस्ति नाम अनुपसर्गे इति कुतः उक्तं नाम अनुपसृष्टाभ्याम् इति कुतः उक्तम् इति तावदेव। मन्ये एषः विषयः भवतां स्पष्टः स्यात्। अद्य एव एतां कक्षां ये प्रविष्टवन्तः सन्ति तेषां प्राक्तनस्य व्याकरणाध्ययनस्य अथवा कृतप्रत्ययस्य कथं प्रक्रिया भवति इति किञ्चित् परिचयः यदि अस्ति तर्हि तेषामपि स्पष्टता भविष्यति। अथवा एतावता ये पाठाः अस्माभिः तत्र स्थापिताः सन्ति समूहे तेषां पाठानां यदि श्रवणं भवद्भिः कृतमस्ति तदापि पूर्णतया स्पष्टता भविष्यति। अन्यथा गच्छता कालेन यदा भवन्तः क्रमशः आरम्भात् पाठान् श्रोष्यन्ति तदा वा स्पष्टता भविष्यति। अधुनापि स्पष्टता भवितुमर्हति क्लेशः नास्ति। यदि शङ्काः भवन्ति भवन्तः प्रष्टुं शक्नुवन्ति।
इदानीम् अत्र मान्यः एकं वार्तिकं पठ्यमानम् अस्ति। वार्तिकम् एवम् अस्ति। आम्, तर्हि पश्यन्तु, वार्तिकस्य पठनात् पूर्वम् एकम् अवधानं कुर्वन्तु। एतावता अस्माभिः एकमेव उदाहरणं पठितम् अस्ति, नाम एकं धातुम् आदाय एव तद्धातुसम्बद्धम् एव उदाहरणं पठितम् अस्ति। सूत्रे धातुद्वयम् अस्ति। गा अर्थात् गै शब्दे इति धातुः अस्ति, पुनश्च पा अर्थात् पापाने इति अपरः धातुः अस्ति। समीचीनं। तर्हि गा सम्बद्धं गै इति धातुसम्बद्धम् उदाहरणमेव सामगः सामगी इति दृष्टम्। ततः उक्तम् उपसर्गे तु सामसंगायः, नाम तत्रैव दलकृत्यविचारः अपि कृतः। इदानीं पा धातुः तु अवशिष्यते खलु, अतः पा धातु विषये तत्र कश्चन नियमः आदौ अस्माभिः ज्ञातव्यः अस्ति। तं नियमं विज्ञाय एव अत्र अग्रिमा अपि स्पष्टता भविष्यति। आम्, ते के नियमाः? सः कः नियमः इति चेत् वार्तिकेन कश्चन अत्र विशेषः उच्यमानः अस्ति। पाधातु सन्दर्भे कः विशेषः इति चेत् तत्र कथयति पिबतेः सुराशीध्वोरिति वाच्यम् इति अस्ति। पुनः पठामि। पिबतेः सुराशीध्वोरिति वाच्यम् इत्यस्ति। नाम अस्य कः अर्थः? अस्य सूत्रस्य, अस्य वार्तिकस्य अर्थः भवति पिबतेः नाम पाधातोः। सः पाधातुः कुत्र पठितः? गापोष्टक इत्यत्र पापा इति इत्यत्र पठितः। पिबतेः नाम पाधातोः टक् प्रत्ययः कदा भविष्यति? टक् प्रत्ययः तदा एव भविष्यति यदा सुरा शीधु एतद्द्वयं यदा उपपदरूपम् अथवा उपपदरूपेण भविष्यति तदा एव। नाम पाधातोः टक् प्रत्ययः यदि करणीयः तदा वयं यत्किमपि उपपदं स्वीकृत्य पाधातोः टक् प्रत्ययस्य विधानं कर्तुं न शक्नुमः। तत्र अस्माभिः पाधातोः सुरा इति उपपदे सति शीधु इति च उपपदे सति एव टक् प्रत्ययः वक्तुं शक्यते। सुरा शीध्वोः सप्तमी विभक्तेः द्विवचनमस्ति। पिबतेः इति पञ्चम्यन्तम् अस्ति, सुरा शीध्वोः सप्तमी विभक्तेः द्विवचनान्तम् अस्ति। अत एव उपपदमतिम् इति शास्त्रेण सुरा इति शीधु इति इत्यनयोः द्वयोः उपपदत्वम् अत्र अवगन्तव्यम्। अस्तु, तर्हि उदाहरणद्वयं पश्यामः। सुरा इति उपपदे सति पाधातोः टकः उदाहरणं दत्तम् अस्ति, सुरापि। शीधु इति उपपदे सति पाधातोः टकः उदाहरणं दत्तम् अस्ति, शीधुपि। वस्तुतः स्त्रीलिङ्गे दत्तम् अस्ति, परन्तु पुल्लिङ्गे अपि उदाहरणं सम्भवति। यथा सुरां पिबति इति सुरापः। तर्हि तत्र सुरा इति कर्मण्युपपदे पाधातोः टक् भवति, टकः अवशिष्यते। आतोलोप इति च इत्यनेन धातोः आकारस्य लोपः भवति। सुराप अ सुराप इति अकारान्तः मूलशब्दः कृदन्तः सिद्धः भवति। ततः पुल्लिङ्गे तु अत्रैव सुप्रत्ययः तस्य रुत्वविसर्गादिकं कृत्वा सुरापः इति रूपं सिद्धं भवति। स्त्रीलिङ्गे टिड्ढाणय द्वयसलग्नः इत्यादि सूत्रद्वारा ङि प्रत्ययः भविष्यति। कुतः? यतः एषः सुरापशब्दः टिदन्तः अस्ति। कथं टिदन्तः अस्ति? यतः अस्य अन्ते टित् प्रत्ययः अस्ति। सः कः? सः टक् इति अस्ति। अतः
सुरापि इति रूपं स्त्रीलिङ्गे सिद्धं भवति। अ, सुरा नाम मदिरा इत्यपि अर्थः भवति, अथवा आयुर्वेदे औषधिविशेषः अपि सुरा शब्देन उच्यते, व्यवह्रियते। एवमेव शीधुं पिबति इति शीधुपः लिङ्गे भविष्यति। स्त्रीलिङ्गे ङि प्रत्ययेन शीधुपी इति च रूपम् अत्र भविष्यति। यथा प्रक्रिया सुरापी इत्येतस्य उक्ता, तद्वत् शीधुपी इत्येतस्यापि अत्र प्रक्रिया अवगन्तव्या भवति। शीधु इत्यपि अ, मदिराविशेषस्य एव एकः भेदः भवति। यथा अद्यत्वे लोके अ, मार्गे पश्यामः खलु, मदिरापणः भवति, तस्मिन् आपणे बहुविध ब्रैटीस्, अथवा चलनचित्रेषु पश्यामः जनाः बहुविध कंपनी अथवा बहुविध ब्रैटी रूपेण पृथक् पृथक् मद्यपानं कुर्वन्ति। तद्वदेव सुरायाः अथवा मदिरायाः एव कश्चन एकः भेदः, एकः प्रकारः शीधु इति पदवाच्यः उच्यते। आम्, इदानीं तद् द्रष्टुं कथं भवति, कुत्र लभ्यते इत्यादिकं तु अहं न जानामि। तदर्थं वाङ्मये द्रष्टव्यं कस्मिन् प्रसङ्गे शीधु शब्दः प्रयुक्तः वर्तते इति अस्ति। इदानीम् एतत्तु उदाहरणद्वयं पादधातुसम्बद्धम् अस्माभिः दृष्टम्। अग्रे कश्चन विशेषः उच्यते। अग्रे कथयति अन्यत्र क्षीरपा ब्राह्मणी इति। नाम अन्यत्र एतेन किम् अत्र अवगन्तव्यम्? अन्यत्र नाम यदा सुरा इति उपपदं नास्ति, शीधु इति च उपपदं नास्ति, सुरा भिन्नं शीधु भिन्नं च उपपदम् अस्ति, तदा तु तत्र स्त्रीलिङ्गे क्षीरपी इति न भविष्यति, अपि तु क्षीरपा इत्येव भविष्यति। तत् कथमिति चेत् क्षीरं पिबति इति क्षीरं पिबति इति विग्रहे तत्र क्षीर इति उपपदे सति पादधातोः आदोनुपसर्गे कः इत्यनेन सूत्रेण क प्रत्ययः भवति मान्यः। अतः क्षीर पा क एतस्य अ इति अवशिष्यते। क्षीर पा अ इति अवस्थायां आतो लोप इति च इत्यनेन सूत्रेण धातोः आकारस्य लोपः भवति। क्षीर पु अ क्षीरप, विभक्तिकारे कृते सति पुल्लिङ्गे तु रूपं सिद्धं भवति क्षीरपः। स्त्रीलिङ्गे तावत् क्षीरप इति अकारान्तात् अजाद्यतष्टाप् इत्यनेन टाप् प्रत्ययः भवति। क्षीरप आ सवर्णदीर्घे च कृते क्षीरपा इति रूपं सिद्धं भवति। अतः सुराशीध्योः उपपदोः सतोः एव तत्र पाधातोः टक् प्रत्ययः भवति, नान्यथा। अतः अन्यत्र अस्माभिः क्षीरपा इति रूपं साधनीयम्। वस्तुतः एतदपि कुतः, नाम स्त्रीलिङ्गस्य एव उदाहरणानि अत्र कुतः उक्तानि इति चेत्, यतः पुल्लिङ्गे तु टक् प्रत्ययं कुर्वन्तु कप् प्रत्ययं कुर्वन्तु रूपं समानमेव लप्स्यते। नाम टक् प्रत्ययद्वारापि सुरापः शीधुपः क्षीरपः इमानि उदाहरणानि लप्स्यन्ते। कप् प्रत्ययद्वारापि सुरापः शीधुपः क्षीरपः इमानि उदाहरणानि लप्स्यन्ते एव। परन्तु स्त्रीलिङ्गे यदि कप् प्रत्ययः एव कृतः तर्हि सुरापीति न लप्स्यते, शीधुपीति न लप्स्यते। तदतु सुरापा शीधुपा इति अनिष्टं रूपं लप्स्यते। अत एव टक् प्रत्ययस्य विधानम् अस्ति।
तत्र सुराशीद्भोः उपपदोः सतोः एव टक् इति प्रत्ययः भवति। यदा तु सुराशीधु भिन्नम् उपपदं भवति तदा तु कप् प्रत्ययः एव भवति। यथा क्षीरपः इत्यादीनि उदाहरणानि लभ्यन्ते इति अत्र विवेकः करणीयः। एषः पाधातुविषयकः कश्चन विचारः दलकृत्य चिन्तनपूर्वकं कृतः। नाम अन्यत्र क्षीरपा ब्राह्मणी इति पश्यन्ति खलु भवन्तः। एषः विचारः वस्तुतः पिबतेः सुराशीध्वोः इत्यत्र सुराशीध्वोः इत्यनयोः पदयोः अन्तर्भावः कुतः एतदादाय कृतः वर्तते। इदानीं तत्र सूत्रे यः पा धातुः अस्ति खलु तेन पा धातुना अत्र अ, पानार्थकः पा धातुः एव गृह्यते। समीचीनम्। अ, तत्र यः रक्षणार्थकः पा धातुः अस्ति इति सः धातुः अत्र पारक्षणे सः धातुः अत्र न स्वीक्रियते। एवं खलु। अतः प्रकृते यदि रक्षणार्थकः पाधातुः अस्ति तदा तु टक् न भविष्यति, तदा क प्रत्ययः एव भविष्यति। अतः तत्र पश्यन्तु, सुरां पाति अर्थात् रक्षति धातुद्वयमस्ति खलु। पाधातोः पानार्थकस्य रूपं कथं भवति? पिबति पिबतः पिबन्ति। सम्यक्। अतः प्रकृते च तत्र पाधातुः एकः पदादिगणस्थः रक्षणार्थः, तस्य तु पाति पातः पान्ति एवं रूपाणि भवन्ति। सः धातुः यदि अस्ति अपि च सुरा इति उपपदम् अथवा शीधु इति उपपदम् अस्ति तर्हि अपि सुरा उपपदे सति पाधातोः टक् प्रत्ययः नैव भवति, क प्रत्ययः एव भवति। अतः प्रकृते तत्र सुरा इति उपपदे सति पा इति रक्षणार्थकः यः धातुः तस्मात् क प्रत्ययः एव भवति। अतः सुरा पा क आतोलोपि इति इत्यनेन धातोः आकारस्य लोपः सुरा प अ। ततः स्त्रीत्वविवक्षायां प्रकृते सुराप इति रूपं सिद्धं भवति। क्षन्तव्यम्, अदन्तत्वाट्टापि सति सुरापा इति रूपं सिद्धं भवति। अर्थे भेदः भविष्यति। सुरापि अर्थात् या सुरां पिबति। हम्म? सुरा इत्यस्य पानं करोति सा सुरापि। हम्म? सुरापा अर्थात् या सुरा इत्येतस्य रक्षणं करोति, केवलं रक्षति नाम। अस्तु, अ, यदि कोऽपि ग्राहकः आगच्छति तदा विक्रयणं करिष्यामि, यदि नागच्छति तर्हि तावता सम्यक्तया संरक्ष्य स्थापयामि इति अत्र विवेकः अस्माभिः करणीयः। तर्हि अहं चिन्तयामि यत् गापोष्टक् इति सूत्रस्थः विषयः अत्र सम्पन्नं भवति। सूत्रस्य एतत् सूत्रमादाय कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु, अन्यथा वयम् अधुना अग्रिमं सूत्रं प्रति गच्छामः मन्ये। अस्तु। इदानीम् अग्रे सूत्रमस्ति हरतेरनुद्यमने च् इति। सूत्रस्य पदच्छेदं पश्यामः। सूत्रे हरतेः इति प्रथमं पदं पञ्चमी विभक्तेः एकवचनान्तम् अस्ति।
हरतेः पञ्चमी विभक्तेः एकवचनं हृञ् इति धातुः अस्ति खलु, तस्य ष्टिपा निर्देशः कृतः अस्ति, नाम ष्टिप् प्रत्ययेन निर्देशः अत्र कृतः वर्तते। द्वितीयं पदं भवति अनुद्यमने इति। अनुद्यमने इति सप्तम्यन्तं पदं भवति। अच् इति प्रथमान्तं पदं भवति। तत्र समस्तपदं भवति सूत्रे अनुद्यमने इति। न उद्यमनम्, अनुद्यमनम्, तस्मिन् अनुद्यमने इति विग्रहः भवति। आ, प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यम्। सुपिस्तः इति सूत्रात् सुपि इति एतस्य अनुवृत्तिः भवति। कर्मण्यण इत्येतस्मात् कर्मणि इति पदस्य अनुवर्तनं भवति। धातोः प्रत्ययः परश्च एते त्रयः अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। सूत्रस्य अर्थः सरलः एव इति कारणतः सूत्रार्थः ग्रन्थकारेण अत्र नोक्तः। तथापि अस्माभिः सूत्रार्थः अवश्यम् अत्र स्वयं करणीयः। तत्र अनुद्यमने अर्थे गम्यमाने, नाम इदानीम् अनुद्यमनं किं भवति इति तु पूर्णतया तदा ज्ञातं भविष्यति यदा वयम् उद्यमनं किं भवति इति ज्ञास्यामः। उदाहरणचर्चावेलायाम् उद्यमनम् अनुद्यमनम् इत्यनयोः पदयोः अर्थस्य पूर्णतया स्पष्टता भविष्यति। सद्यः सरलः सूत्रार्थः सामान्यतया श्रोतव्यः, ग्राह्यश्च। आम्, तत्र अनुद्यमनार्थे गम्यमाने, नाम उद्यमन भिन्नार्थे गम्यमाने, न उद्यमनम् अनुद्यमनम् इत्युक्तं खलु। अनुद्यमनार्थे गम्यमाने सुबन्ते कर्मण्युपपदे हृ इति धातोः, हृयहरणे इति यः धातुः, तस्मात् धातोः अच् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः। सम्यक्। अयं कृत् प्रत्ययः अतः कर्तृर्थे भवति, कर्तरि कृत् इत्युक्तत्वात्। समीचीनम्। उदाहरणं प्रस्तूयते। अंशं हरः इति। सम्यक्। तर्हि अंशं हरति इति अत्र विग्रहः भवति। अंशम् इति कर्मण्युपपदे सति हृ धातोः हरतेरनुद्यमने चित्तेन अच् प्रत्ययः भवति। का स्थितिः जायते? अंश अं हृ अच्। यद्यपि अत्रापि कर्मण्यणित्यनेन अण प्राप्तः भवति, परन्तु तम् अणं प्रबाध्य अत्र अच् प्रत्ययः भवति। सुपो धातु प्रातिपदिकवेतनेन अम् इत्यस्य लोपः भवति, लुक् भवति। अतः अंश हृ अ, अर्थात् अच् प्रत्ययस्य अ अवशिष्यते। अंश हृ अ इति अवस्थायां ततः सार्वधातुकारधातुकवेतनेन धातोः गुणः भवति, नाम हृ इत्यत्र विद्यमानस्य हृवर्णस्य अर् इति गुणः भवति। अंश हर अंश हर, तदा सुप्रत्ययस्य ऋत्वविसर्गादिकं कृत्वा अंशं हरः इति रूपं सिद्धं भवति। यदि तु अण स्यात्, अणः अपवादः एषः अच् न स्यात्, तर्हि अण् प्रत्ययस्य प्रवृत्त्या प्रकृते वृद्धिः स्यात्। अचौण्यणिति इत्यनेन ऋस्थाने आर् इति वृद्धिः स्यात्। तथा चेत् कुम्भं करोति इति
कुम्भकारः यथा तद्वत् अंशं हरति इति अंशहारः इति अनिष्टं रूपं स्यात्। परन्तु अंशहारः नापेक्षितः, अंशहरः अपेक्षितः इति कारणतः प्रकृते विशेषेण अच् प्रत्ययस्य विधानं कृतम्। हम्म? अनुद्यमनार्थे गम्यमाने। समीचीनम्। तत्र प्रयत्नपूर्वकं कस्यचित् प्राप्तिः यदि क्रियते, समीचीनम्, तत् उद्यमनम् इत्युच्यते। पुनः वदामि, प्रयत्नपूर्वकं कस्यचित् पदार्थस्य वस्तुनः वा प्राप्तिः या क्रियते, तादृशी प्राप्तिः उद्यमनम् इत्युच्यते। हम्म? यत्र तादृशः प्रयत्नः न भवति, केवलं कस्यचित् पदार्थस्य कस्यचित् वस्तुनः च स्वीकारः भवति, परन्तु तस्य स्वीकारार्थं कश्चन प्रयत्नः न भवति। सम्यक्। तत् अनुद्यमनम् इत्युच्यते। अतः अंशं हरः को अर्थः नाम, अंशः नाम कश्चन भागः। हम्म? तत् स्वीकरोति तावदेव, परन्तु उद्यमनेन न स्वीकरोति, अनुद्यमनेन एव स्वीकरोति। नाम तस्य अंशस्य स्वीकारे कश्चन प्रयत्नः तेन न क्रियते। हम्म? परन्तु विना प्रयत्नं सामान्यतया तस्य अंशस्य स्वीकारः क्रियते तावदेव। अतः तादृशः अनुद्यमनार्थः प्रकृते अस्ति अंश अंशहरः इति प्रयोगे। इति अत्र किञ्चित् अर्थं मनसि कृत्य उदाहरणस्य विषये चिन्तनं कर्तव्यं भवति। प्रत्युदाहरणं पश्य। अनुद्यमने किम्? हम्म? भारहारः इति। प्रकृते अनुद्यमनार्थः गम्यमानः नास्ति, उद्यमनार्थः अस्ति। अत एव भारं हरति इति विग्रहे भार इति कर्मण्युपपदे हृ इति धातोः अच् प्रत्ययः न, अपि तु कर्मण्यण इत्यनेन अण् प्रत्ययः भवति। यतः अत्र यः हरणकर्ता वर्तते सः भारस्य प्राप्तिम् अथवा नयनम् अथवा उत्थापनं किमपि प्रयत्नेन कुर्वन्नस्ति। प्रयत्नेन कस्यचित् पदार्थस्य प्राप्तिः तु उद्यमनम् इत्युच्यते खलु। यत्र प्रयत्नः नास्ति तत्र अनुद्यमनम् इत्युच्यते खलु, इत्युक्तं खलु पूर्वम्। अतः प्रकृते प्रयत्नेन प्राप्तिः क्रियमाणा अस्ति भारस्य उत्थापनाय नयनाय वा। अतः भारम् इति उपपदे सति हृधातोः अण् प्रत्ययः एव भवति, अच् प्रत्ययः नैव भवति। अतः कारणात् प्रकृते भार हृ अण् अचोङ्यणित्यनेन हृधातोः ऋवर्णस्य स्थाने वृद्धिः भवति। आर् भार हार अभार हार विभक्ति कार्ये कृते भारहारः इति रूपम् अत्र सिद्धं भवति। एतत् सूत्रस्य अस्य उदाहरणं, किञ्च प्रत्युदाहरणम् अर्थात् दलकृत्यम् अत्र विचारितम्। एतावान् एतावान् विषयः यदि स्पष्टः भवति तर्हि प्रकृते पठितस्य अथवा अधुना पठिष्यते यद्वार्तिकं तस्य वार्तिकस्यापि अर्थस्पष्टता जायेत।
इदानीम् अग्रेत्र वार्तिकम् एकम् अस्ति तत् पठामः। पश्यन्तु। वार्तिकमेवमस्ति। शक्तिलाङ्गलाङ्कुशतोमरयष्टिघटघटी धनुष्शुग्रहेरुपसङ्ख्यानम् इति। समीचीनम्। अस्य वार्तिकस्य अर्थः ज्ञातव्यः। अत्र आदौ तु पदच्छेदं पश्यन्तु। शक्तिलाङ्गलाङ्कुशतोमरयष्टिघटघटी धनुषु सप्तमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ग्रहेः पञ्चम्यन्तं पदं भवति। उपसङ्ख्यानम् एतत् प्रथमान्तं भवति। समीचीनम्। प्रथमे पदे इतरेतरयोगद्वन्द्वः अस्ति। पश्यन्तु अत्र अस्य अपि समासविग्रहं कुर्मः। शक्तिश्च लाङ्गलञ्च अंकुशश्च तोमरश्च यष्टिश्च घटश्च घटी च धनुश्च। शक्तिलाङ्गलाङ्कुशतोमर यष्टिघटघटी धनु धनूंषि तेषु। शक्तिलाङ्गलाङ्कुशतोमर यष्टिघटघटी धनुषु। एवम् इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। एकः धातुः अस्ति ग्रह उपादाने। गृह्णाति गृह्णीतः गृह्णन्ति इत्यादि निरूपाणि तस्य धातोः भवद्भिः श्रुतानि स्युः। तस्मात् ग्रह इति धातोः अ, अत्र अच् इति प्रत्ययः भवति। परन्तु कदा? यदा शक्तिलाङ्गल अङ्कुशतोमर यष्टि घटघटी धनुः धनुष एतेषु यत्किमपि उपपदं भवति तदा ग्रहेः इति इकानिर्देशः कृतः अस्ति। ग्रह इति धातोः इक् प्रत्ययेन निर्देशः सूत्रकारेण कृतः अस्ति। तद्विषये चर्चा अस्माकं पूर्वमसकृत प्रवृत्ता एव अस्ति। तर्हि अर्थः सरलार्थः अयमेव। नाम शक्त्यादयः एते ये अत्र उपपदरूपाः शब्दाः पठिताः सन्ति ते यदा उपपदरूपेण भवन्ति तदा ग्रहधातोः तत्र क इति प्रत्ययः भवति इति क्षन्तव्यम्। अच् इति प्रत्ययः वक्तव्यः इति अस्य वार्तिकस्य अर्थः भवति। समीचीनम्। अत्र यद्यपि बहूनि उदाहरणानि सम्भवन्ति परन्तु ग्रन्थकारेण सर्वाणि उदाहरणानि न दत्तानि सन्ति। यतोहि एकं वा उदाहरणद्वयं वा भवन्तः सम्यक्तया ज्ञातवन्तः भवन्ति तदा अन्यानि उदाहरणानि तु स्वयमेव निर्मातुं शक्नुवन्ति। प्रथमम् उदाहरणं पश्यन्तु। शक्तिग्रहः इति। सम्यक्। तर्हि शक्तिं गृह्णाति इति शक्तिग्रहः इति विग्रहः भवति। तर्हि शक्ति इति उपपदे सति ग्रहधातोः कर्मण्यणित्यनेन अण यद्यपि प्राप्तः परन्तु तम् अणं प्रबाध्य शक्तिलाङ्गलाङ्कुशतोमरयष्टि घटघटी धनुषु ग्रहे रूपसङ्ख्यानम् इत्यनेन वार्तिकेन अच् प्रत्ययः भवति। शक्ति ग्रह अ मेलयाम शक्ति ग्रह पुनः सुप्रत्ययः सस्य रुत्व विसर्गादिकं कृत्वा शक्तिग्रहः इति रूपं सिद्धं भवति। यदि तु अण स्यात् तर्हि तु उपधा वृद्धिः स्यात् केन अत उपधायाः इत्यनेन। तथा चेत् शक्तिग्राहः इति अनिष्टं रूपं स्यात्। अपेक्षितं तु किं शक्तिग्रहः इति अस्ति। एवञ्च द्वितीयम् उपपदं किं परिगणितं वार्तिके लाङ्गलम् इति अस्ति। लाङ्गलं नाम दण्डविशेषः काष्ठनिर्मितदण्डविशेषः।
तर्हि लाङ्गलं गृह्णाति, सः लाङ्गलग्रहः, कश्चन वृद्धः वा अथवा यः कोऽपि यः दण्डविशेषं गृह्णाति सः लाङ्गलग्रहः। अत्रापि लाङ्गल उपपदे सति ग्रहधातोः अच् प्रत्यये सति पूर्वदेव सर्वापि प्रक्रिया अस्ति, लाङ्गलग्रहः इति रूपं सिद्धं भवति। ततः अंकुशम, अंकुश अस्ति अन्यत् उपपदम्, अन्यानि उदाहरणानि मूले न दत्तानि सन्ति, तानि अस्माभिः एव स्वयं चिन्तनीयानि। अंकुशं गृह्णाति इति अंकुशग्रहः, नाम गजस्य उपरि उपविशति खलु हस्तिपकः, सः एकं लौहनिर्मितं कीलकविशेषं गृह्णाति हस्ते गजं नियन्त्रयितुम्। तदुच्यते अंकुशम्। अतः अंकुशं यः गृह्णाति सः अंकुशग्रहः भवति। लाङ्गल अंकुश, तदनन्तरमस्ति तोमर। तोमरः एकः आयुधविशेषः भवति, यथा खड्गः, असिः, धनुः, शरः, बाणः एवं भवति खलु। तद्वदेव एकम् आयुधविशेषं वयं चिन्तयितुं शक्नुमः तोमर इति। इतोपि विस्तरार्थं कोशः द्रष्टव्यः। अतः तोमरं यः गृह्णाति सः तोमरग्रहः। यष्टिः, यष्टिः अपि दण्डविशेषः भवति, यष्टिं गृह्णाति यः सः यष्टिग्रहः। सम्यक्। ततः अग्रे अस्ति घटः, घटं गृह्णाति इति घटग्रहः। घटी, घटस्य लघुरूपं भवति घटी। एका घटी तु भवति खलु, यत् वयं समयस्य दर्शनाय हस्ते धरामः, अथवा बृहद्घटी वयं तत्र अ, अत्र क्षन्तव्यं, बृहद्घटीं वयम् अत्र स्थापयामः खलु भित्तौ, सा एका घटी भवति। परन्तु घटस्य लघुरूपमपि घटी इति उच्यते। अतः घटीं गृह्णाति इति घटीग्रहः इति रूपं सिद्ध्यति। एवं धनुः गृह्णाति इति धनुर्ग्राहः। सम्यक्। धनुस् इति मूलतः शब्दः भवति, तस्य सकारस्य रुत्वं भवति, र अवशिष्यते। धनुर्ग्रहः नाम यः धनुषः ग्रहणं करोति सः धनुर्ग्राहः। एवम् अत्र रूपाणि अस्माभिः ज्ञातव्यानि भवन्ति। समीचीनम्। एतद् अस्य वार्तिकस्य विशेषः, अयम् अस्य वार्तिकस्य विशेषः। अन्यदपि अत्र वार्तिकं भवति मान्यः, सूत्रे च धार्येऽर्थे इति अस्ति। तर्हि तत्र कोऽर्थः? नाम सूत्रे च उपपदे, नाम अत्र बहूनि उपपदानि, शक्ति, लाङ्गल इत्यादीनि उपपदानि पठितानि सन्ति खलु। तत्र सूत्र इति उपपदं यदि अस्ति तर्हि तादृशे सूत्र इति उपपदे सति अपि ग्रहधातोः अच् प्रत्ययः भवति, परन्तु कस्मिन् अर्थे? धार्ये अर्थे इति अस्ति। धार्य अत्र धारणम् इति अर्थे। तद् उदाहरणेन भवन्तः इतोपि विस्तरेण स्पष्टतां प्राप्स्यन्ति। यथा सूत्रग्रहः इति अस्ति, तर्हि सूत्रं गृह्णाति, गृह्णाति अर्थात् सूत्रस्य धारणं करोति इति भावः। सूत्रं नाम तदेव उपनयनवेलायां वेदविद्या पठितुकामः ब्रह्मचारी यज्ञोपवीतं धरति खलु। तर्हि यज्ञोपवीतम् एव अत्र सूत्ररूपेण विवक्षितमस्ति, सूत्रशब्देन विवक्षितमस्ति। अतः सूत्रं गृह्णाति इति सूत्रग्रहः इति सूत्र इति उपपदे सति ग्रहधातोः प्रकृते कप् प्रत्ययः, क्षन्तव्यम्, अच् प्रत्ययः भवति। अत्रापि तदेव अण् प्राप्तः भवति, अण् प्रबाद्य अच् प्रत्ययः भवति। सूत्र ग्रह सूत्रग्रहः इति रूपं सिद्धं भवति। समीचीनम्। धार्ये अर्थे नाम धारणं
भवेत् तत्र धारणमिति अर्थः तत्र भवेत् तदा एव इति नान्यथा। अत एव कथयति अग्रे यस्तु सूत्रं केवलम् उपादत्ते न तु धारयति तत्राणेव सूत्रग्राहः इति कोऽर्थः नाम यः कश्चन सूत्रं केवलम् उपादत्ते नाम केवलं गृह्णाति सूत्रं हस्ते गृह्णाति तावदेव न तु धारयति परन्तु तस्य धारणं न करोति तादृश अर्थे गम्यमाने तु यथा तत्र धारणार्थः नास्ति खलु तत्र तु केवलः ग्रहणार्थः अस्ति अतः तत्र तु अण् प्रत्ययः एव भवति अतः सूत्रं गृह्णाति इति नाम केवलम् उपादत्ते उपादत्ते नाम गृह्णाति तावदेव ग्रहणं करोति न तु धारयति अथवा धारणं न करोति तत्र तु अण् एव भवति अतः सूत्र ग्रह अण् अत उपधायाः इत्यनेन उपधा वृद्धिः भवति सूत्र ग्राह असूत्र ग्राह इति रूपं सिद्धं भवति तर्हि पश्यन्तु यदि एषा व्यवस्था पठिता भवति तदा एव वयं ज्ञातुं शक्नुमः सूत्रग्रहः इत्येतस्य कः अर्थः सूत्रग्राहः इत्येतस्य च कः अर्थः उभयोः द्वयोः मध्ये अर्थभेदः अस्ति महान् अर्थभेदः अस्ति सूत्रस्य धारणं करोति यः सः सूत्रग्रहः सूत्रस्य केवलं हस्ते ग्रहणं करोति यः सः सूत्रग्राहः अतः एतां व्यवस्थाम् एताम् अर्थविषयिणीं व्यवस्थां केवलं सः एव ज्ञातुं शक्नोति येन परम्परया सूक्ष्मतया च व्याकरणं पठितं भवति मन्यः एतत् सूत्रगतः एतावान् एव विशेषः भवति किं सूत्रं हरतेरनुद्यमने च अत्र वार्तिकद्वयं पठितं तद्वार्तिकद्वये एषः भवति विशेषः अग्रे वयसि च इति अस्ति सूत्रं तत् सूत्रं वयम् अग्रिमे पाठे पठिष्यामः अद्य तावत् पाठः अत्रैव स्थाप्यते पा पठितांशे अद्यतने तत्र अद्यतने पठितांशे कोऽपि प्रश्नः यदि अस्ति तर्हि उपस्थाप्यताम् अन्यथा मङ्गलमुखेन अस्याः कक्षायाः उपसंहृतिः क्रियते अस्तु मान्यः तर्हि वयं मङ्गलं कुर्मः धन्यवादाः। अस्तु मङ्गलाचरणं कुर्मः ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च वर्णतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हरति मन् तोष्टुज्यमानोऽप्यगुणो विभुर्जयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे षड्विंशतितमः पाठः सम्पन्नतां गतः अग्रिमं सूत्रमादाय अग्रिमे पाठे अग्रिमकक्षायाम् उपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः